सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमो नमः नमः सर्वेभ्यः। मित्राणि, भवतां सर्वेषां हार्दं स्वागतं व्याहृत्य अधुना OPSC PGT संस्कृतपरीक्षायाः द्वितीयम् आदर्शप्रश्नपत्रं प्रस्तौमि। अस्मिन् प्रश्नपत्रे ये प्रश्नाः वर्तन्ते परीक्षायै उपयोगिनः वर्तन्ते। परीक्षार्थिनां कृते इमे प्रश्नाः ज्ञातव्याः इति हेतोः अद्य ते एव आलोच्यन्ते। तर्हि भवद्भिः ससावधानम् अवलोकनीयाः इमे प्रश्नाः। एतादृशाः प्रश्नाः परीक्षायाम् आयास्यन्ति इति मे मतिः। चलतु आरभामहे। अत्र सरलाः अपि प्रश्नाः भवेयुः, सामान्यकठिनाः अपि प्रश्नाः भवेयुः। तर्हि द्वितीये आदर्शप्रश्नपत्रे प्रथमः प्रश्नः वर्तते, जगति छन्दसि कति अक्षराणि भवन्ति? पश्यतु, छन्दसः अक्षरसङ्ख्या का? तत्र निच्रुत् पुनः भूरिक् विराट् स्वराट् इति एतदपि अस्माभिः ज्ञातव्यं। सामान्यरूपेण तत्र सप्तछन्दांसि एव प्रमुखानि भवन्ति। गायत्री, उष्णिक्, अनुष्टुप्, बृहति, पङ्क्ति, त्रिष्टुप्, जगति। तत्रापि निच्रुत् पुनः भूरिक् विराट् पुनः स्वराट् इति क्रमेण अक्षरसङ्ख्या भिद्यते। अत्र जगति छन्दसि कति अक्षराणि भवन्ति इति चेत् एतस्य समीचीनम् उत्तरं भवति 48 48 अक्षराणि भवन्ति जगति छन्दसि। अनुबन्धचतुष्टये न गण्यते। वेदान्तसारे आदौ एव अनुबन्धचतुष्टयं साधनचतुष्टयम् इति एतेषां विषये चर्चा कृता ग्रन्थकारेण। तर्हि तत्र अनुबन्धचतुष्टये अधिकारी विषय सम्बन्धः प्रयोजनम् एतानि चत्वारि अपि अन्तर्भवन्ति। परन्तु तत्र तितिक्षा या वर्तते तस्याः ग्रहणम् अनुबन्धचतुष्टये न भवति। तत्र साधनचतुष्टये समदमादिषटकसम्पत्तिः यत्र अस्ति तत्रैव तस्याः गणना भवति। अतः तितिक्षा अनुबन्धचतुष्टये न आगच्छति। तर्हि उत्तरं भवति तितिक्षा। ऋग्वेदे कति बालखिल्यसूक्तानि भवन्ति? बालखिल्यसूक्तानां संख्या का? पश्यतु, यदि सूक्तसंख्या गच्छति तर्हि 28,100। परन्तु तत्र बालखिल्यसूक्तानां संख्या भवति 11। केवलं यदि सूक्तसंख्या भवति तर्हि 17,100 1017 प्लस् 11 भवति चेत् 1028 सूक्तानि भवन्ति। तर्हि बालखिल्यसूक्तसंख्या भवति 11। रामायणस्य कस्मिन् काण्डे जटायुहननं वर्तते? पश्यतु, कस्मिन् काण्डे किं वर्तते इति प्रश्नः भवति। तर्हि जटायुहननं कस्मिन् काण्डे अस्ति? अरण्यकाण्डे। अधोलिखितेषु कः ध्वनिः स्पर्शवर्गे नास्ति? भाषाविज्ञानस्य विषयः। तत्र अक्षराणां वर्गः वर्तते, ध्वनीनां वर्गः वर्तते। तर्हि एतेषु कः ध्वनिः स्पर्शवर्गे नागच्छति? तर्हि वयं व्याकरणे अपि पठामः कादयोमावसानाः स्पर्शाः। तर्हि अत्र विद्यमानेषु विकल्पेषु श इति स्पर्शवर्गे नागच्छति। तर्हि तस्य सम्यक् उत्तरं भवति स। नीलाम्बरम् इत्यत्र कः समासः? पश्यतु, नीलाम्बरः यदि भवति तर्हि तत्र बहुब्रीहि। नीलम् अम्बरं यस्य, सः भवति नीलाम्बरः। परन्तु अत्र नीलाम्बरम् इति अस्ति।
तर्हि नीलाम्बरं भवति चेत् वस्त्रविशेषं सूचयति, नीलं च तत् अम्बरं, तत् नीलाम्बरं। तर्हि अत्र समासः भविष्यति कर्मधारय समासः, यतोहि नीलम् इति पदम् अम्बरम् इत्यस्य विशेषणं नीलाम्बरम् इति चेत् कश्चित् व्यक्तिविशेषः न भवति, अपि तु वस्त्रम् एव। तर्हि नीलाम्बरं भवति चेत्, पीताम्बरं भवति चेत् कर्मधारयः, नीलाम्बरः पीताम्बरः तथा यदि आगच्छति तर्हि तत्र बहुव्रीहिः। ऋक् तन्त्रं केन वेदेन सम्बद्धं? बहवः चिन्तयेयुः एतत्तु सामान्यं वर्तते, ऋक् इति पदेन ऋग्वेदेन सम्बद्धम् इति ज्ञातुं शक्यते, परन्तु न। ऋक् तन्त्रम् इति साकटायन कृतम्, एतत् प्रातिशाख्यग्रन्थ, अयं प्रातिशाख्यग्रन्थः ऋक् तन्त्रं वस्तुतः ऋक् तन्त्रं सामवेदेन सम्बद्धं वर्तते। एतस्य सम्यक् उत्तरं भवति सामवेद, सामवेदस्य कौथुमशाखासम्बद्धं ऋक् तन्त्रं। याज्ञवल्क्यमतेन प्रत्यभियोगं केषु विवादेषु कर्तुं शक्यते? तर्हि अभियोगः पुनः प्रत्यभियोगः। यदि कश्चित् अभियोगं करोति, मम इदं वस्तु चोरितं केनापि, मम कृते कश्चित् कष्टं ददाति इति अभियोगः, परन्तु कस्मिन् विवादे यः प्रतिपक्षः भवति, यस्य विषये अभियोगः क्रियते, सः पुनः प्रत्यभियोगं कर्तुं शक्नोति, परन्तु सः विवादः कः? साहसः। साहसेषु प्रत्यभियोगं कर्तुं शक्यते। अंगुष्ठमात्रः पुरुषोऽन्तरात्मा इति इयम् उक्तिः कुत्र उपलभ्यते? अंगुष्ठमात्रः पुरुषोऽन्तरात्मा। तर्हि अत्र इयम् उक्तिः यमनचिकेतोपाख्याने एव वर्तते। तत्र कठोपनिषदि इयम् उक्तिः सम्प्राप्यते। तर्हि अंगुष्ठमात्रः पुरुषोऽन्तरात्मा इति उक्तिः कठोपनिषदः। बृहत्कथायाः कर्ता कः? बृहत्कथा, बृहत्कथाम् आश्रित्य अग्रे विविधाः कथाग्रन्थाः बहुभिः विद्वद्भिः विरचिताः, परन्तु उपजीव्यत्वेन आधारग्रन्थत्वेन बृहत्कथा एव गृह्यते। अस्याः बृहत्कथायाः रचयिता वर्तते गुणाढ्यः। हर्षचरिते कति उच्छ्वासाः सन्ति? बाणभट्टकृतः वर्तते। हर्षचरितं गद्यकाव्यं भवति, उच्छ्वासैः विभक्तं बाणभट्टकृतम्। इदं गद्यकाव्यम् अष्टभिः उच्छ्वासैः विभक्तं। तर्हि अत्र उच्छ्वाससंख्या भवति अष्टौ। तर्हि एतस्य सम्यक् उत्तरं भवति अष्ट। महाभारतस्य कस्मिन् पर्वणि भगवद्गीता वर्तते? पश्यतु, प्रमुखः प्रश्नः, सरलः भवति चेदपि अस्माभिः अवश्यं स्मरणीयः। तर्हि महाभारतस्य भीष्मपर्वणि इयं श्रीमद्भगवद्गीता वर्तते। एतस्य सम्यक् उत्तरं भवति भीष्मपर्वणि। सामवेदस्य शाखा न वर्तते। तत्र सामवेदे प्रमुखतया तिस्रः शाखाः सन्ति, कौथुमीय, राणायनीय, जैमिनीय, परन्तु तैत्तिरीय इति शाखा सामवेदस्य नास्ति, कृष्णयजुर्वेदस्य वर्तते। तर्हि एतस्य सम्यक् उत्तरं भवति तैत्तिरीय। न्यायसूत्राणां प्रणेतुः गौतमस्य अपरं नाम किम्? तर्हि अत्र प्रश्नद्वयं भवितुम् अर्हति। न्यायसूत्राणां प्रणेता कः? गौतमः। तस्य गौतमस्य अपरं नाम किम्? वररुचिः, वाचस्पतिः, अक्षपादः, गदाधरः। तर्हि एतस्य सम्यक् उत्तरं भवति अक्षपादः, अक्षपादगौतमः इति। प्रधन एजते
प्रेजते इत्यत्र प्रवर्तते। इत्यत्र किं सूत्रं प्रवर्तते, कः सन्धिनियमः अत्र प्रवर्तते, तर्हि अत्र एङ्गी पररूपम्, एङ् इति परे अस्ति, पश्यतु, प्रधन एजते यदा भवति एङ्गी इति कथनेन तस्मिन् इति निर्दिष्टपूर्वस्य इति परिभाषा अपि अत्र आगच्छति। तर्हि अत्र ए इति एङ् इत्यस्य अंशः, अतः एङ्गी पररूपम् इति सूत्रम् अत्र प्रवर्तते। एतस्य सम्यक् उत्तरं भवति एङ्गी पररूपम्। छात्राणां मैत्रः पटुः, अत्र कीदृशी षष्ठी वर्तते? छात्राणां मैत्रः पटुः, पश्यतु, षष्ठी शेषे षष्ठी अर्थात संबंधे षष्ठी अपि भवति, प्रतिपदविधाना षष्ठी भवति, निर्धारणे षष्ठी भवति, उपपद षष्ठी अपि भवति। परन्तु अत्र या षष्ठी वर्तते सा षष्ठी निर्धारणे षष्ठी अस्ति। यतश्च निर्धारणम् इति सूत्रेण तत्र षष्ठी पुनः सप्तमी अनयोः ग्रहणं क्रियते। तर्हि छात्राणां मैत्रोः पटुः, गवां कृष्णा बहुक्षीरा, नृणां ब्राह्मणः श्रेष्ठः, एवं गच्छतां धावन् शीघ्रः। तर्हि एतादृशानि उदाहरणानि यत्र दृश्यन्ते तत्र निर्धारणे षष्ठी भवति। समुदायात् एकदेशस्य पृथक्करणं निर्धारणं भवति। सांख्यमते प्रमाणम् इष्टं, पश्यतु, अस्माकं OPSC PGT पाठ्यक्रमे तत्र दर्शनभागे फिलोसोफी, इंडियन फिलोसोफी यथा अस्ति तत्र, तर्हि तत्र सांख्यदर्शनमस्ति, न्यायदर्शनमस्ति, वेदान्तदर्शनमस्ति। तर्हि एतेषु प्रमुखतया सांख्यकारिका, वेदान्तसारः, पुनः तर्कसङ्ग्रहः, तर्कभाषा, इमे ग्रन्थाः अवलोकनीयाः। तर्कभाषा भवति चेत् वरं, तर्कसङ्ग्रहः न भवतु, तर्कभाषा भवति चेत् वरं। तर्हि सांख्यदर्शनस्य प्रमाणसङ्ख्या का? तर्हि सांख्यमते प्रमाणं त्रिविधम् इष्टं भवति। तर्हि एतस्य सम्यक् उत्तरं भवति त्रिविधम्। भारतामृतमहाकाव्यं कस्य कृतिः? कंट्रीब्यूशन ऑफ ओडिशा टू संस्कृत लिटरेचर। ततः प्रश्नः सः, भारतामृतमहाकाव्यस्य रचयिता कः वर्तते? तर्हि एतस्य सम्यक् उत्तरं भवति रायदिवाकरमिश्रः। रघुवंशे कति सर्गाः सन्ति? महाकाव्येषु एकं महाकाव्यम् आश्रित्य एतादृशः प्रश्नः भवितुम् अर्हति। SSB लेक्चरर् परीक्षायाः प्रश्नपत्रे अपि प्रश्नः सम्भवति यत् कस्मिन् महाकाव्ये कति सर्गाः सन्ति। तर्हि रघुवंशे सर्गसङ्ख्या वर्तते 29। तर्हि एतस्य सम्यक् उत्तरं भवति 29, 19 सर्गाः। अभिज्ञानशाकुन्तलस्य कतमे अंके दुर्वाससः वृत्तं वर्तते? दुर्वासा कस्मिन् अंके तस्य चरितं वर्तते नाटके? तर्हि एतस्य सम्यक् उत्तरं भवति 4थे अंके। 4थे अंके एव तद्वृत्तान्तम् आगच्छति। वस्तुतः दुर्वाससः दर्शनं न भवति, परन्तु तद्विषये चर्चा तत्र अस्ति, कथनं तत्र अस्ति। अतः 4थे अंके इति एतस्य समीचीनम् उत्तरं भवितुम् अर्हति। एवं प्रकारेण अस्मिन् प्रश्नपत्रे वयं प्रमुखान् प्रश्नान् आलोचितवन्तः। वस्तुतः अधिकाः प्रश्नाः भवन्ति चेत् वीडियो बृहत् भवति, सर्वेषां कृते कष्टप्रदं भवति, भवताम् एकाग्रता अपि क्षुण्णा स्यात्। इति कारणेन स्वल्पाः प्रश्नाः प्रदर्श्यन्ते। अग्रेपि एतादृशानि प्रश्नपत्राणि आदाय अहं भवतां समक्षम् आयास्यामि। तर्हि अहं चिन्तयामि अयं प्रयासः भवतां सर्वेषां कृते उपकाराय कल्पेत। कृपया भवन्तः अन्येषां परीक्षार्थिनां कृते
एतत् प्रेषयन्तु, अन्यान् अपि प्रेरयन्तु। सर्वे सफलाः स्युः, न हि वन्ध्या सरस्वती। भवतां सर्वेषां कृते मदीयाः शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादः।